मुनित्रय प्रार्थना। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। अस्यां कक्षायां प्राग्दीव्यतो अण् इति प्राग्दीव्यतीय आर्धेषु प्रत्ययानि वदामः। 4187 स्त्री पुंसाभ्यां नै स्नयौ भवनात्। स्त्री पुंसाभ्यां नै स्नयौ भवनात्। प्राग्दीव्यतो अण् इत्यस्मात् प्राग्दीव्यतः इति अनुवर्तते। हियर भवनात् प्राक् इत्यस्य अन्वयः भवनात् इति शब्देन। भवन शब्दः उच्यते अनन्तरं धान्यानां भवने क्षेत्रे इति पंचमाध्याये द्वितीयपादे प्रथमसूत्रे वक्ष्यते। तत्र भवन इति शब्दः वर्तते, तस्मात् प्राक् इत्यर्थः। भवनात् प्राक् इत्युक्ते भवन संशब्दनात् पूर्वम् इत्यर्थः। दट् मीन्स् भवन संशब्दनात् पूर्वं ये प्रत्ययाः विहिताः तत्र इत्यर्थः, तेषु अर्थेषु इत्यर्थः। स्त्री पुंसाभ्याम् इत्युक्ते स्त्री इति शब्दात् पुंस् इति शब्दात्, स्त्री नाम वुमन्, पुंस् मैन्, एतयोः शब्दाभ्याम् इत्यर्थः। यथाक्रमं नै स्नै इति प्रत्ययौ भवतः केषु अर्थेषु भवनात् भवनसंशब्दनात् प्राक् ये अर्थाः वक्ष्यन्ते तेषु अर्थेषु इत्यर्थः। अत्र स्त्री इति शब्दात् नै प्रत्ययः। नै तत्र अन्तिमं यकारः हल् हलन्त्यमिति तस्य लुक् भवति, तस्य इत्तु भवति। अनन्तरम् अत्र बिकास् आफ् दट् यकार, बिकास् आफ् नित्वात् तत्र आदिवृद्धिरपि भवति, बिकास् दिस् इस् तद्धित प्रत्यय। एण्ड् पुंस् शब्दात् स्नै, तत्रापि ञ इति इत्तु भवति, तस्य इत्वेन आदिवृद्धिर्भवति। स्न इति प्रत्ययस्य साक्षात् रूपं, नै इत्यस्य प्रत्ययस्य साक्षात् रूपं न इति। सो दि वृत्ति विल् रन् लैक् दिस्। प्राक् भवन संशब्दनात् ये अर्थाः वक्ष्यन्ते तेषु अर्थेषु स्त्री शब्दात् पुंस् शब्दात् च यथाक्रमं नै स्नै इति एतौ प्रत्ययौ भवतः। What are the meanings we are intending to be proposed in this sutra? प्राक् भवनात् तस्य अपत्यं तत्र भवः तस्य अपत्यम् इत्यर्थे ये प्रत्ययाः उच्यन्ते
Tasya apachyam means his son or daughter. Tatra bhavaha exists there icharthe. Tasya samuhaha, the collection of those icharthaha. Tata agataha, tataha agataha, emanating from that. Tasmai hitam, that is hitam means kshemam karam, good, good for that icharthe. एतेषु अर्थेषु स्त्री शब्दात् नै प्रत्ययः पुंस शब्दात् स्नै प्रत्ययः. उदाहरणम् उच्यते. तत्र भवः इत्यर्थं स्वीकुर्मः. स्त्रीषु भवम् exists in women इत्यर्थः. स्त्रीषु भवम् इत्यर्थे अत्र स्त्री शब्दात् नै प्रत्ययः. स्त्री प्लस न आदि वृद्धि स्त्रै, स्त्रै प्लस न. अत्र बिकास् स्त्रै कंटेन्स रेफा, रेफादनन्तरं नकारस्य नकारः, सो इट बिकम्स नकार बिकम्स नकार. स्त्रैणम् इति रूपं भवति. स्त्रैणं मीन्स स्त्रीषु भवम् इत्यर्थः. तथैव पुंस शब्दात् पुंस प्लस स्नै आदि वृद्धिः पौंस भवति. पौंस्नं, पौंस्नं नाम पुंसु भवम् इत्यर्थः. एक्सिस्ट्स इन मेल्स. इतरेषु अर्थेषु अपि एवमेव भवति. स्त्रीणां समूहः इत्यर्थे स्त्री शब्दात् नै स्त्रैणम्. पुंसा स्त्रीणां समूहः इत्युक्ते दि कलेक्शन ऑफ विमेल्स, द कलेक्शन ऑफ विमेन. पुंसां समूहः दि कलेक्शन ऑफ मेन इत्यर्थे पुंस प्लस स्नै पौंस्नम्. तत आगतम् इत्यर्थे स्त्रीभ्यः आगतम्. दैट मीन्स इट हैज एमिनेटेड फ्रॉम विमेन. स्त्रैणम् स्त्री प्रत्ययात् नै प्रत्ययः, स्त्री शब्दात् नै प्रत्ययः. पुंभ्यः आगतम् एमिनेट्स फ्रॉम मेन इत्यर्थे पुंस प्लस स्नै पौंस्नम्. तस्मै हितम् इत्यर्थे स्त्रीभ्यः हितम्, that creates good for the women इत्यर्थः. स्त्रैणम् स्त्री प्लस नै, पुंस प्लस स्नै पौंस्नम्, पुंभ्यो हितम् इत्यर्थे. अत्र प्राग्भवनात् इति उक्तम्. तत्र प्राक्भवनात् इति प्रत्ययेषु एकं प्रत्ययं वर्तते, प्रत्ययः वर्तते एकः. 5.114 सूत्रे, we'll be getting it in the 5th chapter only. That sutram is tena tulyam kriya ched vatihi iti. Vati iti pratyayah tatra vihitah. Kasmin ardhe tena tulyam kriya, tasya kriya tena tulyam bhavati. The action of this particular person is as good as, equal to the action of the other. So by this pratyaya vati, that means vat, vat pratyayah vihitah. Etadapi bhavanat पूर्वमेव वर्तते. किंतु अस्मिन् अर्थे स्त्री शब्दात् वा पुंस शब्दात् वा एतद् न स्ना इति प्रत्ययौ न भवतः. किमर्थं न भवतः? पाणिनि महाशयेन अन्यस्मिन् एकस्मिन् सूत्रे स्त्रियाः पुंवत् इति उक्तवान्. स्त्रियाः पुंवत्, स्त्रीलिंगस्य पुंलिंग भावो भवति इत्यर्थे.
तस्मिन् सूत्रे पुंवत् इति शब्दः प्रयोक्तः. That means the action of that will be just like for men. That means the Strilinga will be converted to Pumlinga ityarthah. Tatra Pumvat iti shabdasya prayogah kritah Panini Mahashayena. Tena atra vat prachayah bhavanat prakeva vartate. Kintu tasmin visaye vat prachayasya visaye Pums shabdat स्नै प्रत्ययः न विहितः पाणिनि महाशयेन. तेन स्त्रियाः पुंवत् इति सूत्रम् एतद्विषयं ज्ञापयति अस्मान्. वतिप्रत्ययान्तस्य शब्दस्य पुंवत् एव भवति. वत् इत्यस्य अर्धे स्नाव नाव न भवतः इति. स्त्रीवत् इत्येव भवति. स्त्रीवत् नाम यथा स्त्री करोति तथा एषः करोति इति. एवं पुंवत्, पुंवत् and श्रीवत्. Now let us go to the next sutra. द्विगोर लुग अनपत्ये प्राग्दीव्यतः इति अनुवर्तते. द्विगोर लुक् अनपत्ये, द्विगोः लुक् अनपत्ये इति संधि विच्छेदः. अत्र द्विगोः इत्युक्ते द्विगु इति शब्दात् षष्ठी, द्विगोः सम्बन्धी इत्यर्थः. नाम द्विगुनिमित्तकाद् ये प्रत्ययाः भवन्ति तेषु इत्यर्थः. What is द्विगु? Earlier in Samasa Prakaranam we have dealt with this. Sankhya-purvo द्विगुः इति सूत्रम्. द्विगु संज्ञा सूत्रम्. यस्मिन् समासे संख्यावाचक शब्दः पूर्व शब्दः भवति, पूर्वपदं भवति, तद् द्विगु समासः इति उच्यते. एवं द्विगोः सम्बन्धी यः प्रत्ययः प्राग्दीव्यतीयेषु अर्थेषु तस्य लुक् भवति, तस्य लोपः भवति. द्विगुनिमित्तत्वात् यः प्रत्ययः विहितः तस्य लुक् भवति. अनपत्यार्थे, that means earlier pragdivyateshu we have narrated the meanings in which the pratyayas are imposed. Tasya apachyam, tasmin visaye atra द्विगोः लुक् न भवति. द्विगोः निमित्तस्य प्रत्ययस्य लुक् न भवति इत्यर्थः. That means अनपत्ये इत्युक्तं, न अपत्ये अनपत्ये. यत्र प्राग्दीव्यत् प्रत्ययः अपत्यार्थकः भवति तत्र एतत् द्विगोर्निमित्तस्य प्रत्ययस्य लुक् न भवति इत्यर्थः. So the vritti of the sutram will run like this. द्विगोः यः सम्बन्धी यस्य निमित्तत्वेन तद्धितः प्राग्दीव्यतीयः अपच्य प्रत्ययम् एकं वर्जयित्वा तस्य लुक् भवति. Now let us take some examples to clarify it. पंचसु कपालेषु संस्कृतः इत्यर्थे. This is a prakriya done in the yajnas. Some homa dravyam, it is purified in 5 kapalas with some mantras. So panchashu kapaleshu samskritaha. Samskritaha means tasya gunasya adhikyam krutam ityarthaha. Panchashu kapaleshu samskritaha ityarthe पंचकपाल इति समासो भवति. संस्कृतः इति तद्धितप्रत्ययः उपयुक्तः अत्र. तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण अत्र द्विगुसमासः उत्पादितः. पंचकपाल इति. Because pancha is a संख्यावाचक शब्द, this becomes द्विगुसमास. संस्कृतम् इत्यर्थे.
अत्र अण् प्रत्ययः पञ्चकपाल संस्कृतम् इत्यर्थे संस्कृतम् इत्यर्थे तद्धितप्रत्ययः अण् पञ्चकपाल प्लस् अण् अण् प्रत्ययस्य लुक् भवति because अण् प्रत्यय has been created here for the reason of द्विगु समास द्विगोर् निमित्तस्य. So when that is dropped, it becomes panchakapala panchakapalah. एवं च दशकपालेषु दशसु कपालेषु संस्कृतः इत्यर्थे दशकपाला. द्वौ वेदौ अधीते इति विग्रहे he studies two types of Veda इत्यर्थे तदधीत तद्वेद इति अण् प्रत्ययो भवति. अत्र द्विवेद इति द्विगुसमासो भवति. तदधीत तद्वेद इति अण् प्रत्ययः यदा कर्तव्यं भवति तत्र द्विवेद इति द्विगुसमासो भवति. तत्र अण् प्रत्ययस्य लुक् भवति. सो द्विवेद एव शिष्यते द्विवेदः. एवं त्रीन् वेदान् अधीते इति विग्रहे अपि त्रिवेद इति द्विगुसमासः द्विगोर् निमित्तकस्य अण् प्रत्ययस्य लुक् त्रिवेदः. What is the effect of अण् प्रत्ययस्य लुक् here? Because अण् प्रत्यय is dropped there, the आदिवृद्धि aspect has not been done here. आदिवृद्धि भवति चेत् द्वै भवति अथवा त्रै भवति. That action is not indicated here because the प्रत्ययस्य अण् लुक् अभवत्. Then why did we say अनपत्ये? अपत्यार्धे यः प्राग्दीव्यतीयार्धेषु वर्तते प्रत्यय तत्र द्विगोर् निमित्तस्य लुक् प्रत्ययस्य लुक् न भवति इति प्रत्युदाहरणं दातव्यम् अस्माभिः. द्वयोर्देवदत्तयोः अपत्यम् इत्यर्थे अपत्यार्धे तद्धितप्रत्ययः. अत्र द्विगुसमासः करणीयः. द्विदेवदत्त इति. दिस् इस् अकारान्त. सो तस्य अपत्यम् इत्यर्थे अकारान्तत्वात् इय प्रत्ययः. अत इय इति सूत्रेण द्विदेवदत्त प्लस् इय. अत्र बिकास् दिस् इय इस् नाट् ड्राप्ड् हियर्, बिकास् दिस् इस् अपत्यार्ध प्रत्ययः, आदिवृद्धिर्भवति. आदिवृद्धिना किं भवति? आदिवृद्ध्या किं भवति? द्विदेवदत्त प्लस् इ इति स्थिते द्वैदेवदत्त प्लस् इ तस्येति च इति अन्तिम अकारस्य लोपः भवति. द्वैदेवदत्त प्लस् इ द्वैदेवदत्तिः इति रूपं भवति. द्वयोर्देवदत्तयोः अपत्यमित्यर्थे. एवञ्च त्रयाणां देवदत्तानाम् अपत्यमित्यर्थे त्रिदेवदत्तशब्दात् इय प्रत्ययस्य लुक् भवति. लुक् न भवति अपत्यार्धः इति कृत्वा. लुक् न भवति चेत् आदिवृद्धिर्भवति. त्रैदेवदत्तिः इति रूपं भवति. नौ प्राग्दीव्यतीयेषु अर्थेषु एव एतत् कार्यं भवति इत्युक्तम्. यत्र प्राग्दीव्यतीय इति तस्मात् इतरस्य प्रत्ययः इतरप्रत्ययः भवति चेत् तस्य एतत् कार्यं न भवति. किं कार्यं? लुक् इति कार्यं न भवति. नाम द्विगोर् निमित्तस्य प्रत्ययस्य लुक् न भवति. उदाहरणं तस्य इदम् इत्यर्थे त्रिपारायण इति
शब्दात् इति द्विगुसमासात् तस्य इदम् इत्यर्थे ठक् प्रत्ययः, ठञ् प्रत्ययः. So here तस्य इदम् इत्यर्थः प्राग्दीव्यतीयेषु न भवति, तस्मात् बाह्यः भवति, तस्मात् इतरः भवति. So in this context of this meaning ठक् प्रत्ययस्य अत्र लुक् न भवति. सो द्विपारायण इति आदिवृद्धौ द्वै भवति. द्वै पारायण प्लस् ठस्य इकः, द्वै पारायण इकः, यस्येति च अकारलोपः, द्वै पारायणिकः इति शब्दस्य रूपम्. Another aspect is यत्र तद्धितप्रत्ययः द्विगोर्निमित्तत्वेन आगतः तत्रैव तस्य लुक् भवति इत्युक्तत्वेन तस्य इदम् इत्यर्थे यद्यपि तद्धितप्रत्ययः किन्तु अत्र पञ्चकपालशब्दात् तस्य इदम् इत्यर्थे द्विगोर्निमित्तः इदमिति नास्ति. तस्य इदमिति द्विगोर्निमित्तकं नास्ति, पञ्चकपालस्य इदम् इत्यर्थे भवति. सो दिस् तद्धितप्रत्ययः द्विगोः निमित्तकः न भवति इति कृत्वा तस्य लुक् न भवति. सो पञ्चकपाल प्लस् अण्, अत्र अण् इत्यस्य लुक् न भवति. Why? Because अण् is not imposed here because of द्विगु. तस्य इदम् इत्यर्थे imposed. So पञ्चकपाल प्लस् अण् इति स्थिते आदिवृद्धिर्भवति, पाञ्चकपालम् इति रूपं भवति. Now let us go to the next sutra. गोत्रे अलुक् अचि प्राग्दीव्यतः इति अनुवर्तते. गोत्रे अलुक् अचि इति सन्धिविभागः. अलुक् मीन्स् लुकः निषेधः इत्यर्थः. गोत्रप्रत्ययानां लुक् कुत्र विहितम्? In the second adhyaya, in the fourth chapter, from 63 sutra onwards up to 70, Gotra Prachayanam Luk Vihitam. We have dealt with this long time back. Yaskadibhyo Gotre Luk. This is a 63rd sutra in second chapter, fourth adhyaya. Second chapter, fourth pada. Tasmadarabhya Agastya Kaundinyyoho Agasti Kundinachi Gotre Luk. Tatparyantam Ebhyaha Shabdebhyaha Gotra Prachayanam Lug Uktaha Tesham Ajadisu Pragdivyatiyesu Ardheshu Vihita Prachayanam Luk Pratishiddhyate Anena Sutrena. So this vritti is to be followed very carefully. Yatra Gotra Prachayanam Luk Vihitaha Yeshu Ardheshu Luk Vihitaha Gotra Prachayanam Luk Atra Ajadisu Prachayeshu Pareshu Lukaha Pratishedha. Now let us take some examples. Gargasya gotrapatyam ityarthe gargadibhyo yain. Atra gotrapatyam iti, this paribhashika padajalam we have already explained. Let us remember it once again. Gotrapatyam means apatyam pautra pravruti gotram ityartha. That defines Gotrapatya Sanya. What is Gotrapatyam? In a particular Vamsha, a Mula Purusha will be there. Mula Purushat Vamshasya Utpattir Bhavati.
tasya progeny, tasya generations afterwards. So, the generations after the third generation, that means Pautra Prabhuti. Pautra means grandson, son's son. Grandson iti avadhi tasmat param yani apachyani bhavanti, whoever are sons and daughters, tebhyah gotrapachya prachayah bhavati. So that gotrapachyam is taken here. So gargascha gotrapachyam ityarthe gargadibhyo yai iti vachyamana sutrena garga shabdat yai vihitah. Gotrapachyarthe. Garga plus yai. So this creates adivruddhi gargya iti bhavati. Then gargascha gotrapachyani ityarthe bahutva vivachayam, when plural number is to be taken, yai prachaye prapte, same yai prachaya is प्राप्यते एकवचने द्विवचने बहुवचने च, किंतु बहुवचने तस्य लुक् भवति यञ्योश्च गोत्रे बहुषु लुक् इति अस्माभिः द्वितीय अध्याये पठितं, तस्य लुक् भवति। अनेन किं भवति, अत्र गर्गाणां छात्राः इत्यर्थे अत्र छात्र विषयः एतदपि गोत्रापच्यमेव। गोत्रम मीन्स जन्मगोत्रम एंड विद्यागोत्रम। विद्यागोत्र विषये छात्राः इत्यर्थः। गर्गाणां छात्राः इत्यर्थे प्राग्दीव्यतीयेषु अर्थेषु यद् लुक् विहितं पूर्वं तस्य लुकः प्रतिषेधः। तेन किं भवति, अत्र गर्ग शब्दात् अत्र इति गर्गाणां छात्राः, गर्ग शब्दात् आदिवृद्धौ कृतायां गार्ग इति प्राप्तं। सो गार्ग प्रथम अच्छि वृद्धिः आकारः। सो दिस गेट्स वृद्ध संज्ञा। सो वृद्ध संज्ञात् वृद्धात् छः इति सूत्रेण अत्र छप्रत्यये विहितः गर्गाणां छात्राः इत्यर्थे। सो छ मीन्स ईय, छ इज रिप्लेस्ड बाय ईय। सो ईय इज अजादि प्रत्ययः। सो अजादि प्रत्ययानां विषये प्रकृत सूत्रेण अलुक् कृतः, लुकः निषेधः कृतः। सो what will happen, garga plus cha, garga plus iya, yasyeti cha iti akara lopah, garg bhavati, gargiya iti bhavati. So gargiya bahuvachane gargiyaah. So atra lukah pratishedah asit. Evam cha similarly vatsanam chatraah ityarthe वात्सीयाः, अत्रेयाणां छात्राः इत्यर्थे आत्रेयीयाः, करपायनानां छात्राः इत्यर्थे खारपायणीयाः। Now here गोत्रे अलुक् इत्युक्तम्। गोत्रार्धे ये गोत्रापच्यार्धे ये प्रत्ययाः उक्ताः तत्र लुकः निषेधः भवति इत्युक्तम्। सो इतरेषां विषये लुकः निषेधो न भवति। फॉर एग्जाम्पल कुबली इति शब्दः वृक्षविशेषः, वृक्षविशेषस्य नाम कुबली इति। कुबल्याः विकारः फलम् इत्यर्थे, दट् मीन्स् कुबली वृक्षस्य विकारः, कुबली वृक्षात् उत्पन्नं फलम् इत्यर्थे
तत्र ऐ प्रत्ययः उच्यते। फले लुक् इति सूत्रेण तस्य लुक् भवति। कुबलस्य इदम् इत्यर्थे अजादौ चे प्रत्यये परे प्रतिषेधो न भवति, बिकास् दिस् इस् अ कुबलस्य इदम् इति इदम् इत्यर्थे विहितः प्रत्ययः, गोत्रापत्यार्थे नास्ति। सो हियर् छे प्रत्यये परे प्रतिषेधो न भवति। किमर्थं गोत्रप्रत्ययार्थकस्यैव निषेध इति कारणात्। एवं लुक् तद्धितलुकि इति सूत्रेण स्त्रीप्रत्ययस्यापि लुक् भवति। अत्र स्त्रीप्रत्ययः कुबली इत्यत्र ईकारः स्त्रीप्रत्ययः, तस्यापि लुकि सति ऐ अपि लुप्ते वृद्धि अभावात् वृद्धत्वं नास्ति इति कारणतः अण्णे एव भवति, न तु छः। तस्मात् कुबल प्लस् अण् कौबलं कस्मिन् अर्थे? कुबलस्य इदम् इत्यर्थे कौबलम्। एवं बदर्याः फलं तस्य इदम् इत्यर्थे बादरम्। नौ अजादिषु प्रत्ययेषु परेषु एव लुकः निषेधः। तेन वै दिस् अजादि प्रत्ययेषु परेषु इत्युक्तं? गर्गेभ्यः आगतम् इत्यर्थे गर्गशब्दात् रूप्यप्रत्ययः, तदा आगतम् इत्यर्थे रूप्यप्रत्ययः, गर्गेभ्यः आगतम्। दिस् रूप्यप्रत्ययः अजादिर्नास्ति, हलादिः। सो हियर् लुक् न भवति। गर्गरूप्यम्। एवं गर्गमयं, मयट् प्रत्ययः गर्गमयं। देन् प्राग्दीव्यतीयेषु अर्थेषु एव एतत् कार्यं भवति। फॉर एग्जाम्पल तस्मै हितम् इत्यर्थे प्राग्दीव्यतीय अर्थेषु नास्ति। एवं किमर्थं? दीव्यतः परेण विधानात्। गर्गेभ्यो हितम् इत्यर्थे छप्रत्ययस्य लुक् न भवति, छस्य ई आदेशः। सो गार्ग प्लस् छ, गार्ग प्लस् ईय, गार्गीयम् इति अत्र रूपं भवति। अनदर थिंग इज गोत्रस्य बहुषु लोपिनः बहुवचनान्तस्य प्रवृत्तौ द्वेकयोः अलुक् इति वार्तिकमेव वाक्यं। बहुवचने एव तस्य लुक् भवति, एकवचने च द्विवचने च तत् लुकः प्रतिषेधः भवति। बहुवचने वृत्तौ एव गोत्रप्रत्ययानां लुक् भवति। लुकः परस्य एकवचनरूपे द्विवचनरूपे च लुकः निषेधः भवति। दट् मीन्स् लुक् न भवति इत्यर्थः। उदाहरणं बिद इति शब्दात् गोत्रार्थे ऐ प्रत्ययः, बहुवचने अयः लोपः भवति, बिदाः इति रूपं भवति। बिदानां युवा अपत्यम् इत्यर्थे इय प्रत्ययो भवति। ञक्षत्रियार्षन्युतो यूनि लुक् अण् इयोः इति सूत्रेण द्वितीयाध्याये चतुर्थपादे उक्तं। तस्य प्रत्ययस्य लोपे एकवचने बैदः इति, द्विवचने बैदौ इति। अत्र बैदः इत्यत्र बिद शब्दात् प्रत्ययस्य लोपे सति एकवचने बैदः इति, द्विवचने बैदौ इति रूपं भवति। बहुवचने तु बिदाः एव भवति। नौ लेट अस् गो टु द नेक्स्ट सूत्र। यूनि लुक् प्राग्दीव्यतीये अचि इति अनुवर्तते। अगेन यूनि, यूनि मीन्स युवन् इति शब्दात् यूनि इति सप्तमी। यूनि मीन्स युव प्रत्ययार्थ विषये इत्यर्थः। इतः पूर्वं गोत्रापत्यं दिस् संज्ञा हैज बीन एक्सप्लेन्ड।
अपत्रं पौत्र प्रभृति गोत्रम् इति। जीवति वंशे तु युवा इति अनन्तरसूत्रम्। यत्र वंशः न मीन्स् वंशस्य मूलपुरुषः जीवति तत्र अपत्रं पौत्र प्रभृति युवा प्रत्ययाः भवन्ति। सो यूनि मीन्स् युव प्रत्ययस्य परे इत्यर्थः। प्राग्दीव्यतीये अजादौ प्रत्यये विवक्षिते यद् युव प्रत्ययस्य उत्पद्यमानः भवति तस्य लुक् भवति। That means युव प्रत्यय is not yet produced, but we are having that mind to produce युव प्रत्ययः, then युव प्रत्ययस्य लुक् भवति इत्यर्थः। तस्मिन् निवृत्ते युव प्रत्ययस्य लुकि निवृत्ते यो यतः प्राप्नोति स ततो भवति। प्राग्दीव्यतीयेषु अर्थेषु एव। इतः पूर्वं प्राग्दीव्यतीयार्थाः उक्ताः, तेषु अजादिः अत्र परामृश्यते। तत् प्रयोक्तुं तत् अजादिप्रत्ययस्य प्रयोक्तुकामः कश्चन भवति, तस्य बुद्धौ स्थितम् इतोपि अप्रयुक्तं तद् परामृश्यते अस्मिन् सूत्रे। तत्र युवप्रत्ययस्य लुक् भवति। तस्मिन् लुकि सति ततः पूर्वं यः स्थितः स एव भवति। उदाहरणम् उच्यते, फाण्टाहृतस्य अपत्यं। फाण्टाहृतः इति कस्यचन मुनेः नाम। फाण्टाहृतस्य अपत्यमित्यर्थे अकारान्तत्वेन अत इय इति इय प्रत्ययो भवति। फाण्टाहृतिः इति रूपं भवति। तस्मात् युवप्रत्ययः फाण्टाहृतस्य अपत्यं युवा इत्यर्थे फाण्टाहृत मिमताभ्यां न पियौ इति सूत्रेण फाण्टाहृत शब्दात् न प्रत्ययो भवति। सो दट बिकम्स फाण्टाहृति शब्दात् युव प्रत्ययः न। फाण्टाहृत हृति प्लस न यस्येति च इति इकारस्य लोपः। फाण्टाहृतः इति रूपं। तस्य छात्राः इत्यर्थे विवक्षिते अर्धे युवप्रत्ययस्य विधानं बुद्धिस्थं भवति। तत्र छात्राः इति विवक्षिते अर्धे युवप्रत्ययस्य लुक् भवति। यूनि लुक् इति प्रकृतसूत्रात् युवप्रत्यये लुकि फाण्टाहृति इति इगन्तरूपमेव प्रकृतिरूपं सम्पन्नं भवति। तस्मात् इयश्च इति सूत्रेण अण् भवति। तेन फाण्टाहृताः इति रूपं भवति। फाण्टाहृतस्य अपत्यं युवा इत्यर्थे फाण्टाहृताः। तस्य छात्राः इत्यर्थे फाण्टाहृताः। एवं भागवित्तशब्दादपि उदाहरणं भवितुमर्हति। भागवित्तस्य अपत्यं भागवित्तिः अत इय। तस्य अपत्यं युवा वृद्धात् ठक् भवति। वृद्धात् ठक् सौवीरेषु बहुलम् इति सूत्रेण ठक् प्रत्ययः। सो ठकि कृते भागवित्तशब्दात् भागवित्तिकः इति रूपं भवति। भागवित्तिकस्य छात्राः इत्यर्थे पूर्ववत् युवप्रत्ययो लुकि भवति। भागवित्ति इति रूपं भवति। इयश्च इति सूत्रेण अण् भवति। तेन भागवित्ताः इति रूपं भवति। ए थर्ड एग्जाम्पल इज तिकस्य अपत्यम् इत्यर्थे तिकादिभ्यः फिञ् इति वक्ष्यमाण 154 सूत्रेण तैकायनिः इति रूपं भवति। तस्य अपत्यं युवा इत्यर्थे फेश्छः इति सूत्रेण च प्रत्ययो भवति। तैकायनीयः इति रूपं भवति। तस्य छात्राः इत्यर्थे युवप्रत्ययस्य निवृत्तिर्भवति।
तेन तैकायनी एव रूपं भवति। वृद्धात् छः इति सूत्रेण छ प्रत्यय तैकायनीयाः इति अन्तिमं रूपं भवति। एवं अनदर एग्जाम्पल आल्सो वी कैन टेक कपिञ्जलात् शब्दात् तस्य अपत्यमित्यर्थे कापिञ्जलादिः, तस्य अपत्यं युवा इत्यर्थे कुर्वादिभ्यो ण्यः इति प्रत्ययेन सूत्रेण ण्यः प्रत्ययो भवति। देन् द रूपं विल बी कापिञ्जलाद्यः। य ण्य मीन्स् नकार इत्वं भवति य, कापिञ्जलाद्यः। तस्य छात्राः इत्यर्थे ने निवृत्ते कापिञ्जलादिः इयश्च इति अण् कापिञ्जलादाः इति रूपं भवति। एवं अनदर फिफ्थ एग्जाम्पल आल्सो हैज बीन नरेटेड इन द शास्त्र। ग्लुचुकस्य अपत्यमित्यर्थे, ग्लुचुकः इति कस्यचन नाम, मुनेः नाम। ग्लुचुकस्य अपत्यमित्यर्थे प्राचां बुद्धात् फिन् बहुलम् इति सूत्रेण फिन् प्रत्ययः। ग्लुचुकायनिः पश्य फडघजघाम् इति सूत्रेण आयनादेशः। ग्लुचुकायनिः फिन् इकार सहित फकारः, फा गेट्स आयनादेशः, इकार सहित फकार विल गेट आयनि। ग्लुचुकायनिः इति रूपं भवति। तस्य अपत्यं युवा इत्यर्थे प्राग्दीव्यतो अण् इति सूत्रेण ग्लौचुकायनः इति रूपं भवति। तस्य छात्राः इत्यर्थे युवप्रत्ययस्य निवृत्तिर्भवति। स एव पूर्वप्रत्ययः अण्णेव भवति। ग्लौचुकायनाः इति रूपं भवति। एतत् कार्यम् अत्र सूत्रे उक्तं कार्यम् अजादिषु प्रत्ययेषु एव भवति। सो हलादिप्रत्ययेषु युवप्रत्ययस्य लुक् न भवति। उदाहरणं फाण्टाहृतशब्दात् रूप्यप्रत्ययः, रूप्यप्रत्ययः हलादिप्रत्ययः। फाण्टाहृतरूप्यम् इति रूपं भवति। मयट् प्रत्यये कृते फाण्टाहृतमयम् इति रूपं भवति। एतत् कार्यमपि प्राग्दीव्यतेषु इत्यर्थेषु एव, तस्मिन् इतर अर्थे न भवति। भागवित्ति शब्दात् प्राग्दीव्यतो अत्र भिन्न अर्थे अजादि प्रत्यये युवप्रत्ययस्य लुक् न भवति। भागवित्तिकाय हितम् इत्यर्थे छ प्रत्ययः। सो that will not be dropped. भागवित्तिकीयम् इति रूपं भवति। Now let us go to the next sutra, 91st. फक् पियोः अन्यतरस्याम्। यूनि लुक् इति पूर्वसूत्रात् अनुवृत्तिः। फक् पियोः अन्यतरस्याम्। पूर्वसूत्रेण लुक् नित्यं प्राप्तम्। अत्र फक् पि इति प्रत्ययद्वयस्य अन्यतरस्यां विकल्पेन लुक् भवति इत्यर्थः। फक् एण्ड् पि दे आर् युवप्रत्ययास्। फक् पियोः युवप्रत्ययोः प्राग्दीव्यतीयेषु अर्धेषु अजादौ प्रत्यये परतः विवक्षिते अन्यतरस्यां लुक् भवति। Let us go into the examples. गर्गादिभ्यो गोत्रापत्यार्धे गर्गादिभ्यो यै इति 105th सूत्रात् यै कृते गार्ग्य इति रूपं भवति। तस्मात् युवप्रत्ययः युवापत्यार्धे यै इयोश्च इति फक् भवति। गार्ग्यायणाः फक् इति पा इत्यस्य आदेशः आयन। गार्ग्यायणाः तस्य छात्राः इत्यर्थे वृद्धात् छः इति प्राप्तं। छस्य ई आदेशः। तस्मिन् विवक्षिते युवप्रत्ययस्य फक् इत्यस्य लुक् भवति। तेन गार्गीयाः इति रूपं भवति। पक्षान्तरे विकल्पम् इत्युक्तं पक्षान्तरे युवप्रत्ययस्य अलुकि गार्गायणीयाः इति रूपं भवति। सो गार्गीयाः इति
लुकि कृते रूपं लुकि अकृते रूपं गार्ग्यायनीयाः। एवञ्च गर्गशब्दात् उदाहरणम् उक्तं, वत्सशब्दात् उच्यते, वत्सशब्दात् फकि लुकि वात्सीयाः। अलुकि सति पक्षान्तरे वात्स्यायनीयाः। अत्र फी प्रत्ययस्यापि एवं प्रकारेण विकल्पेन लुक् भवति। यस्कशब्दात् शिवादिभ्यो अण् इति सूत्रेण अण् गोत्रापत्यार्धे अण् यास्कः इति रूपं भवति। युवा प्रत्यार्धे प्रत्ययार्धे अणो द्विचः इति पिञ् भवति। यास्कायनिः तस्य छात्राः इत्यर्थे वृद्धादृक्षः। युवापत्ये लुकि सति यास्कीयाः इति रूपं भवति। अलुकि सति पक्षान्तरे यास्कायनीयाः इति रूपं भवति। नौ लेट अस् गो टु द नेक्स्ट सूत्र। तस्य अपत्यम्। तस्य अपत्यम् इति पूर्वविहितानां प्रत्ययानाम् इतः परं विहितानां च प्रत्ययानां च विषये एतत् सूत्रम्। तस्य इति सस्यन्तं, सस्यन्तेन निर्दिष्टः अपत्यम् इत्यर्थे यथाविहितं प्रत्ययाः भवन्ति, अनादिप्रत्ययाः भवन्ति। प्राग्दीव्यतो अण् अनादिप्रत्ययाः भवन्ति। अत्र अपत्यमात्रं गृह्यते। लिङ्गवचनादिकम् अन्यत् सर्वमपि अत्र अविवक्षितं, केवलम् अपत्यमात्रम्। उपगोः अपत्यम् इति उदाहरणम्। उपगु शब्दात् अण् प्रत्ययः, उपगु प्लस् अण्। अत्र नित्वात् आदिवृद्धि औपगु ओर् गुणः इति सूत्रेण उकारस्य गुणः औपगो अ अवादेशः औपगवः इति रूपम्। अश्वपतेरपत्यम् इत्यर्थे we have already studied this in 84th sutra. अश्वपति शब्दात् अण् प्रत्ययः, तस्य अपत्यम् इत्यर्थे। अश्वपति अकारः आदिवृद्धि आश्वपतः इति रूपं भवति। अश्वपति इति अत्र इकारः यस्येति च इति लोपो भवति, तस्मात् अण् आश्वपतः। दितेरपत्यम् इत्यर्थे earlier we have studied this in 85th rule. दितेः अपत्यम् इत्यर्थे दिति शब्दात् ण्यः प्रत्ययः। दिति प्लस या आदिवृद्धि दैत्यः। उत्सस्य अपत्यम् इत्यर्थे already we have studied this in 86th rule. ऐ प्रत्ययः, उत्सा प्लस ऐ औत्सः। Earlier in the same class as the first sutra we have studied स्त्री शब्दात् नै प्रत्ययः। स्त्रीषु भवं, स्त्रीभ्यः आगतं, स्त्रीणां समूहः, स्त्रीभ्यः इत्यम् इत्याद्यर्थेषु। अत्र स्त्री शब्दात् नै प्रत्ययः। स्त्रैणम् इति रूपं पूर्वं साधितं। पुंस शब्दात् स्नै, तेषु एव अर्थेषु। नाम तत्र भवः, तत आगतः, तस्य समूहः, तस्मै हितम् इत्यर्थेषु। पुंस प्लस स्नै पुंस्नम्। अत्र by in the next pada we are going to deal with unadayah tasyedam ityarthe. Not unadayah, an ichadayah. Pragdivyato an iti anadayah. Tasyedam iti sutrena. Tasya apachyam iti apachyardham api idam ityarthe bhavati. Tasya apachyam tasya idam. We can say apachyam also idam madhye agachyati. Idam madhye idam ityarthe eva bhavati. Ataha tasya apachyam sutram gatardhameva punaha atra किमर्थम अत्र तस्य अपच्यम इति पुनः सूत्रस्य करणम इति
आशंका भवत्येव तस्य निवारणाय उच्यते तस्य इदमिति अर्थे विहितस्य अण् प्रत्ययस्य बाधकाः भवन्ति छ इत्यादि प्रत्ययाः अपच्यार्थे ते बाधकाः अत्र न भवेयुः इति अस्य सूत्रस्य प्रकृतसूत्रस्य अनिवार्यता भवत्येव अदर एग्जाम्पल्स आर भानोरपत्यम भानु शब्दात् अण् भानु प्लस अण् और गुणः भानो अवादेशः भानवः नाउ लेट अस गो टू द नेक्स्ट सूत्र एको गोत्रे गोत्रमित्यत्र अत्र गोत्रमिति पारिभाषिक गोत्र शब्दः स्वीक्रियते तस्य अपत्यं गोत्रम् इत्युक्तं किल तत् पारिभाषया एव अत्र गोत्र शब्दस्य स्वीकरणं कर्तव्यं न तु लौकिक गोत्रं स्वीकरणीयं सो व्हाट इज द मीनिंग ऑफ दिस सूत्र अपत्यं पौत्र प्रभृति गोत्रम् इति तस्मिन् विवक्षिते अपत्यं पौत्र प्रभृति इत्युक्तं पौत्र ऑनवर्ड्स ग्रैंडसन ऑनवर्ड्स सो तत्र अनेकानि अपत्यानि भवन्ति सो मेनी ग्रैंडसन्स विल बी देयर ग्रैंडसन्स एंड ग्रेट ग्रेट ग्रैंडसन्स सो प्रत्येकस्मिन् अपत्यार्थे प्रत्ययस्य उत्पत्तिर्भवति इति प्रसङ्गः आगतः अत्र नियमः क्रियते कः नियमः इति एतद् नियमसूत्रम् एको गोत्रे गोत्रे एकः एव प्रत्ययो भवति इति नियमः सर्वे अपत्येन युज्यन्ते पौत्र प्रभृति अपत्यं गोत्रापत्यम् इत्युक्तं युवा तस्य वंशति जीवेतु युवा इत्युक्तं यत्र एकः प्रत्ययः भवति सर्वाणि अपत्यानि तेनैव प्रयुज्यन्ते गोत्रार्थे एकः एव अपत्य प्रत्ययः भवति इति नियमः सर्वाणि अपत्यानि एकस्मिन्नेव अपत्यार्थे निबिडीकृतानि भवन्ति इति सूत्रस्य रहस्यम् उदाहरणम् उच्यते गर्गस्य अपत्यम् अत इ इति सूत्रेण गार्गिः इति रूपं गर्ग प्लस इ आदिवृद्धिः गार्ग प्लस इ गार्गिः गर्गश्च गोत्रापत्यमित्यर्थे गर्गादिभ्यो ञै इति सूत्रेण ञै प्रत्ययः गार्ग्यः गार्ग्यस्य अपत्यम् इत्यर्थे अपि गार्ग्यः इत्येव रूपं भवति गार्ग्यशब्दात् पुनः प्रत्ययस्य उत्पत्तिर्न भवति एतदेव अत्र सूत्रस्य विषयः गार्ग्यशब्दात् गोत्रार्थे पुनः प्रत्ययः न भवति एतेन नियमेन सह गार्ग्यस्य अपत्यमित्यर्थे यत् ञै प्रत्ययः भवति तत् गार्ग्यशब्दात् न भवति परन्तु गर्गशब्दादेव भवति इति अपि नियमः वर्तते एतेन सूत्रेण क्रियते विविधेषु गोत्रार्धेषु यत् प्रत्ययो भवति सः एकस्मात् एव प्रकृतेरेव भवति इति भावः प्रकृतेः च गोत्रापत्यात् च मध्ये सर्वस्मिन् व्यवहितजनिते अपि यत्र यत्र व्यवहिताः भवन्ति दट् मीन्स् गैप्स् आर् देर् बिट्वीन् अपत्यास् तत्र गोत्रापत्ये गर्गशब्दात् य एव भवति इति नियमः गार्ग्यः तेन गार्ग्यः इति सर्वेषाम् अपत्यानां विषये गार्ग्यः एव इति यत् उक्तं पूर्वं यै प्रत्ययः तदेव भवति एवञ्च नाडायनः नडादिभ्यो पक् इति पक् प्रत्ययः विहितः फस्य आयनादेशः नाडायनः सर्वेषाम् अपत्यानां विषये नाडायनः इति पक् प्रत्ययः एव भवति प्रकृतस्वरूपात् नौ लेट अस् टेक् दि नेक्स्ट सूत्रं 94
गोत्राद् यूनि अस्त्रियां, गोत्राद् यूनि अस्त्रियाम् एषोऽपि नियमः। यूनि इत्युक्तं, यूनि मीन्स् युवप्रत्ययस्य विषये इत्यर्थः। यूनि अपत्ये युवापत्य अर्धे विवक्षिते गोत्रादेव प्रत्ययो भवति, न परमप्रकृत्यनन्तरयुवभ्यः। एषः नियमः स्त्रियां न भवति इत्यर्थः। विवरणं क्रियते। युवापत्यमित्यर्थः विवक्षितश्चेत् गोत्रप्रत्यययुक्तपदादेव प्रत्ययो भवति, परन्तु मूलप्रकृतिशब्दात् परस्य, मूलप्रकृतिः इत्युक्ते वंशस्य आदिपुरुषः, तस्मात् शब्दात् परस्य युवापत्यसंज्ञकात् न भवति। कस्मात् भवति? गोत्रप्रत्ययेन युक्तपदादेव भवति। उदाहरणं, गर्गस्य गोत्रापत्यं गार्ग्यः, गर्गादिभ्यो यै इति सूत्रात्। गार्ग्यः, गर्गात् मूलपुरुषात् तृतीयः। एषः गार्ग्यः इत्युक्ते गर्ग इति मूलपुरुषः, गर्गात् तृतीय जनरेशन्, थर्ड जनरेशन्। गार्ग्यस्य युवापत्यमित्यर्थे गोत्रप्रत्ययान्त गार्ग्यशब्दात् यञ्योश्च इति सूत्रात् पक् प्रत्ययः। गार्ग्यायणः, गार्ग्यस्य तृतीयः, दट् मीन्स् गर्गस्य पञ्चमः, गर्गस्य षष्ठः सप्तमः इत्यादि अर्थेषु अपि गार्ग्यायण इत्येव रूपं भवति। एवं दक्षशब्दादपि, दक्षस्य दाक्षायणः, प्लक्षस्य प्लाक्षायणः। उपगोः गोत्रापत्यम् औपगवः, औपगवः औपगवस्य युवापत्यमित्यर्थे औपगविः। एषः उपगोः पञ्चमः, उपगोः षष्ठः सप्तमः इत्यादिषु अर्थेषु अपि औपगविः इत्येव रूपं भवति। एवं नाडायनिः। अस्त्रियाम् इत्युक्तं किल? अस्त्रियां मीन्स् स्त्रीलिङ्गे तु युवाप्रत्ययसंज्ञा न भवत्येव, गोत्रापत्यमेव भवति। मूलप्रकृतपुरुषस्य पञ्चमी षष्ठी इत्यादि युवतीनां युवापत्यं न भवति, गोत्रापत्यमेव भवति इति एको गोत्रे इति नियमात् गर्ग इति मूलपुरुषसम्बन्धो गार्गी इति रूपमेव भवति, गार्गायणी इति रूपं न भवति। एवञ्च दाक्षी, स्त्रीलिङ्गे दाक्षी इति रूपं, दाक्षायणी इति रूपं न भवति, प्लाक्षी इति रूपं, प्लाक्षायणी इति रूपं न भवति। With this, let us come to the end of this lesson with Shanti mantra. Om Sahana Bhavatu Sahanau Bhunaktu Saha Viryankaravavahai Tejasvinavadhitamastu Ma Vidvishavahai. Om Shanti Shanti Shanti.